सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च
पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने, दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्, अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं, सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः, सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने, दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्, अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं, सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः, सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः, तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने, दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्, अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं
प्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं
विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने। दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्। अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने। दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्। अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय
सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च
स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रं हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रं हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रं हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तित
चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्
अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने। दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्। अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने। दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्। अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति।
विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरा
पूजितो वरदायकः। इदं गणपतिस्तोत्रम् यः पठेत् भक्तिमान् नरः, तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रम् यः पठेत् भक्तिमान् नरः, तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रम् यः पठेत् भक्तिमान् नरः, तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ ह्रां ह्रीं ह्रूं
प्रदोऽसि त्वं सिद्धिबुद्धि प्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धि प्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धि प्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमुच्यते। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशय पराय परमात्मने लम्बो
अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने। दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्। अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चति। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने। दुष्टारिष्टविनाशय पराय परमात्मने। लम्बोदरं महावीर्यं नागयज्ञोपशोभितम्। अर्धचन्द्रधरं देवं विघ्नव्यूह विनाशनम्। ॐ ह्रां ह्रीं ह्रूं रौं ह्रः हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रियः। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः। तस्य देहं च गेहं च स्वयं